परिहार द्वार महालक्ष्मी तिरकाल पदे नमो नमः पदे नमो नमो स्वरी नर्मदे सिंधु कावेरी जलेस्मिन् सन्निधिं कुरु कलशस्थितवर्णदेवताक्षाय नमः पुंडरीकाक्षाय नमः पुंडरीकाक्षाय नमः अंदरू కూడా మనం ఒకసారి గణపతికి నమస్కారం చేయండి ओम गणपति गुम्मवामहे कविं कवीनावमश्रुतस्तमं ज्येष्ठराजं ब्रह्मणस्पदः नश्वकुमारभिषेकाय इन्द्रश्रमहेतु स्कन्धाय नमः स्कन्धं साङ्गं सायुधं सवाहनं सहस्राभरणभूषितम् हरिहर सुब्रह्मण्येश्वर स्वामिने नमः गोक्षीरधामं देवेश गोक्षीरेण मया कृतं स्नपनं देवदेवेश गृहाण शशिशेखर पयस्नानं समर्पयामि पयस्नानस्वामिने नमः आप्यायत्वतने बुधे विश्वदस्तोमवृष्णियं भवावहजस्य सङ्घते पयस्नानं समर्पयामि पयस्नानान्ते शुद्धोदकस्नानं समर्पयामि आपो इष्टामयो भुवस्तादेवादेनः कुशतीर्वमातरः तस्मादलिङ्गमाव दरिद्रां दधिः दरिद्रावर्णकारिशं विष्णोर्विश्वस्य वादिनः सुरभिणोमुखाकरत्राण आयुगुंशिकारिषतो सुब्रह्मण्येश्वरस्वामिने नमः दत्तं मम शान्ति प्रदो भव सुब्रह्मण्येश्वरस्वामिने नमः दत्ना मधुना स्नपयामि इदं मधुमया दत्तं तव पृष्ठत्वमेव च गृहाण शम्भो हराभ्यः शर्करेण स्नपयामि शर्करा स्नानान्ते शुद्धोदकस्नानं समर्पयामि शञ्चमे मयश्चमे प्रयञ्चमे नुकामः याते श्रीशिवता शिवं भभूवते अयिगुच्छ सर्वाञ्जम्भयन् सर्वाचयातदान्यः अदयस्ताम्रो अर्णवस्तु मङ्गलः हे चेम्दवदशागुं एडैमहे ससत्पनीलग्रीवाशन्न शेषन आभ्रशन्तिः याते हेति मेरुष्टमहस्ते भभूवते दनुः तयास्माकर्भुज नमस्ते विष्णवे उभाभ्यां नमो शिवतराय च त्र्यम्बकं यज शिवतराय च नमस्तेत्याय च कौल्याय च पार्याय च वार्याय प्रतरणाय च उत्तराय च मातार्याय च लाज्यश्वाय च वेणीर्वमातरः तस्मातरङ्गमावो यस्य क्षराजमता आभोजने राजनः దీని కాగానే తర్వాత ఒక సీక్వెల్గా స్వాములందరూ కూడా వచ్చి స్వామివారికి పాలాభిషేకం చేసి కూర్చోతారు. మంచిగా స్వామివారి అభిషేకం అయినంత వరకు కూడా స్వామివారి నామస్మరణ చేస్తూ అభిషేకం అయిన తర్వాత మనం మీరందరూ కూడా అభిషేకం అంటే స్వాముల सर्व जगन्नाथ यावत् पूजा अवसानकं तावत्त्वं దేవతలందరికీ కూడా సేనానాయకుడు అంటే నువ్వు ఎక్కడున్నా కూడా 14 లోకాలు ఎక్కడున్నప్పటికీ కూడా